मेतु ते विश्वतः सोमवृष्णीयं भवावाजिस्य संगधे क्रावण्णो कारिशं जिष्णोरस्वस्य वाजिनः सुरभिणो मुखाकरत्प्रण आयुगं शीतार्षत् ॐ शुक्रमसि ज्योतिरसि तेजोसि देवो वस्सवितोत्मा त्वच्छिद्रेण पवित्रेण वसो सूर्यसरस्वतिः मधुवातारदायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधी मधुमत्तमतोषसि मधुमत्पाद्यवगमृजः मधुदौर्यस्नः पिता मधुमानो वनस्पतिर्मधुमाकुण्डसूर्या माद्वीर्घावो भवन्तु नः ॐ स्वाधुर्मवस्य दिव्याय जन्मने स्वाधुरिन्द्राय स्वहवीतु नाम्ने स्वाधुर्मित्राय वरुणाय वायवे बृहस्पतिये मधुमामधाभ्य फलनीर्या फलापुष्पायास्य पुष्पणीः बृहस्पतिप्रसूतास्तानो मन्त्रं गमसः आपोहिष्टामयो भोस्तानूर्जे दधातनां हेरणाय चक्षसे यो विश्वतमो रसस्तस्य भाजीयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मथा आपो जनयथा च नः। श्री विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर देवताभ्यो नमः इति शुद्धोदक नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो अरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः स्तीर्त्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च लाभ्याय च नमः षष्ठ्याय च फेन्याय च नमः सिकात्याय च प्रवाह्याय च वै नमो नमः भवे भवेनादि भवे भवस्वां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमो सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ॐ सहस्रशीर्षः पुरुषः सहस्राक्ष सहस्रपात्स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दिशाङ्गुलं पुरुषये वेदगुं सर्वं यद्भूतं यच्च भव्यं तामृतत्वस्येषानः यदन्येनातिरोहति एतावानस्य महिमा अतोऽध्यायाविष्टपुरुषः पादोऽसि विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादो भोगै पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यक्रामतो शासनानसमे अपि कार्तिक मासोत्सवांगत्वेन मंडप आवाहित सर्वाभ्यो देवताभ्यो सहित गणपति सुब्रह्मण्य धर्मशास्त्रा सहित श्री विशालाक्षी अन्नपूर्णासमेत काशी विश्वेश्वर देवताभ्यो नमः कर्पूरानंद नीराजनं दर्शयामि आनंद नीराजनानंद शुद्धाचमनीयं समर्पयामि नमस्करोमि नमः पार्वतीपतये हर हर महादेव हर शंभो शंकर श्रीमद् रमारमण गोविंदो हरि।